अनुराधा भगिनी। सर्वेभ्यो नमो नमः। एकक्षणं भगिनि, एका सूचना अस्ति, यस्य कस्यापि प्रस्तुतिः अस्ति स वीडियो उद्घाट्य एव वदिष्यति। आम् भगिनि, करोतु। या कुन्देन्दु तुषारहारिधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्कर प्रभृतिभिः दैवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा शुक्लां ब्रह्मविचारिसारे परमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदाम् जाड्यान्धकारापहा हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां बुद्धिप्रदां शारदां। धन्यवाद। धन्यवादः भगिनि। अग्रे येन संस्थानेन अयं कार्यक्रमः आयोजितः तस्य संस्थानस्य गीतनिमित्तम् अहं निवेदयामि आर्या भगिनी। आर्या भगिनी संस्थानगीतिकां प्रस्तौतु। श्रुतिसार भार विचार हारं ग्राहयत् प्रतिपलमलं निज संस्कृतिं जनमोहिनीं संवर्धयत् कविकुलकलं ऋषिमुनिमहापुरुषादिभूषित संस्कृतं जनयत् श्रुतं संस्थानमे जयतु भुवि उत्तरप्रदेशजमाद्भुतं वसुधादिकविकमनीय रचना सारकं गुडिमन्दिरम् भवभूति पंचम वेद भारत भाव भावन चंदिरम कवि कालिदास कला कलापम दर्शयत कवि संश्रितम संस्थान में तजयतु भुवि उत्तर प्रदेश पथ संसर्जकं प्रादेशिकं गुरुदर्शकं भाषा प्रसारणधर्मणि नमलाखिकं बुधभावितं संस्थानमे तर्जयतु भुवि उत्तरप्रदेशि जमाद्भुतं योगप्रयोगपुरोहितं त्रिसुराष्ट्रवैभवरक्षकं निद्रानिमीलितचक्षुषा हृदमेव नेत्रविमोचकं स्मॉल ऑर्डर हमारे पार्टनर द्वारा कैंसिल कर दिया गया है। अगर ये ऑर्डर आपने लेने से मना किया है तो 1 दबाएं। अगर आपको ये ऑर्डर चाहिए तो 2 दबाएं।
दिनं सर्वेषां कृते शुभं भवेत्। धन्यवादः। धन्यवादः भगिनी। अस्माकं सौभाग्यमस्ति यत् अस्माकं कार्यक्रमः अयं स्वतन्त्रतादिवसे आयोज्यते। अतः सर्वादौ भवतां स्वतन्त्रतादिवसस्य स्वाधीनतादिवसस्य हार्दिकं स्वागतम्। अद्य भवताम् उपस्थितानां एकेन गीतेन स्वागतं कर्तुम् अहं निवेदयामि अस्माकं छात्रां ज्योत्स्ना भगिनी। नमो नमः सर्वेभ्यः। श्री गणेशाय नमः, श्री सरस्वत्यै नमः। प्रणति भावैर्व्याहरामः स्वागतं शुभवन्दनम्। प्रणति भावैर्व्याहरामः स्वागतं शुभवन्दनम्। शब्दपुष्पैराच रामः शब्दपुष्पैराच रामः श्रीमतामभिनन्दनम्। प्रणति भावै व्याहरामः स्वागतं शुभवन्दनम्। अतिथिदेवा वयं हृदयम् अतिथिदेवा वयं हृदयम् अक्षतै पावै समन्तस्मिन् विधाय प्रीतिकुङ्कुममक्षतैर्भावै समन्तस्मिन्निधाय नयनदीपैर्वयं कुर्मो नयनदीपैर्वयं कुर्मो मतिमतां नीराञ्जनम्। प्रणतिभावैर्व्याहरामः स्वागतं शुभवन्दनम्। प्रणतिभावैर्व्याहरामः स्वागतं शुभवन्दनम्। स्वागतं शुभवन्दनम्। स्वागतं शुभवन्दनम्। धन्यवादः। जयतु भारतं, जयतु संस्कृतम्। धन्यवादः ज्योत्स्ना भगिन्यै अपि। अस्तु, अग्रे ये अस्माकम् अद्य अतिथयः सन्ति तेषां परिचयं कारयितुम् अस्माकं प्रशिक्षकासु निवेदयामि स्तुति महोदयां। स्तुति महोदया। स्तुति भगिनी। आमामस्मि अहमत्र। क्षम्यतां, मम अत्र चलच्चित्रं न उद्घटति समस्यायामस्मि। अस्तु, चलामः तावत् अग्रे। धन्यवादः सञ्चालिकायै, नमः संस्कृताय सभायै। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्यै जगतः पितरौ वन्दे पार्वती परमेश्वरौ। उत्तर प्रदेश संस्कृत संस्थानेन सञ्चाल्यमानायाः अस्याः योजनायाः अस्मिन् प्रेरणासत्रे अस्माकं परम सौभाग्यं यत् अद्य स्वतन्त्रता दिवसोपलक्ष्ये श्रीमद् भागवत महापुराणस्य टीकाकारः आचार्य चरण श्रीधर स्वामिना विरचितं भावदीपिका ग्रन्थस्य अनुवादकः अथ च माधुरी टीका माधुरार्थयोः लेखकः डॉक्टर शालिग्राम शास्त्री वर्यः अत्र अस्माकं मध्ये प्रेरकरूपेण
विराजन्ते। एतत् मम परम सौभाग्यं यत् एतादृश विभूतीनां परिचयं कारयितुम् अहम् अत्र आदिष्टा अस्मि। धन्यवादः पुनः सञ्चालिकायै। परिचयम् उदितुम् अहं तु केवलं प्रयासमेव करोमि, यतोहि तावती प्रतिष्ठा शास्त्रीवर्याणाम् अस्ति यावत् पर्यन्तं तु अहं चिन्तनमपि न कर्तुं शक्नोमि। एते महाभागाः उत्तरप्रदेशस्य बुन्देलखण्ड भूभागस्य जालौन जनपदस्थ हरकुटीर द्वितीयं नाम अस्ति हरकौती इति नाम्ना ग्रामे जन्म लब्धवन्तः। एते महाभागाः तात्कालीन वाराणसेय संस्कृत विश्वविद्यालयात् प्रथमश्रेण्यां मध्यमा शास्त्री साहित्याचार्यं च कृतवन्तः। कर्णपुर विश्वविद्यालयतः स्नातकं परास्नातकम् अपि प्रथमश्रेण्याम् एव कृतवन्तः। 1981 तमे वर्षे कुमायूं विश्वविद्यालय नैनीतालतः महाभागानां विद्यावारिधिः सम्पन्ना जाता। परम विद्वांसः एते महाभागाः जालौन जनपदस्य उरई नगरे सेवानिवृत्तः संस्कृत प्रवक्ता, संस्कृत कविः, रचनाकारः, प्रख्यात संस्कृत सेवी च वर्तन्ते। संस्कृत साहित्यस्य आकाशपटले देदीप्यमानानां दिनकरसदृशानां प्रकाशितानाम् एतेषां महाभागानां विषये चित्रकूट तुलसी पीठाधीश्वरैः जगद्गुरु रामानन्दाचार्यैः स्वामी रामभद्राचार्यैः उक्तं यत् शालिग्रामं सुशिष्टं कविवर मधुना काव्यमेतत् पठन्तं विद्यावन्तं विशिष्टं विनतं अतिशय देवाभाषा प्रवीणम् शिष्टाचारैः समेतं शिवशरणगतं साधुचर्यं सुकृत्यम् विद्या विद्योतितान्तः करणम् अवितरम् अविरतं ह्याशिषा योजयामः। एकं परिचयम् इतोपि अहम् उदितुम् इच्छामि यत् एते महाभागाः मम मातुः गुरवः अपि वर्तन्ते। इतोपि अधिकं वक्तुं मम सामर्थ्यः नास्ति, अतः अत्रैव अहं परिचयम् एतदेव वदामि। तथापि महाभागानां रचनासु यदि वदामि चेत् रचनासु मुख्यत्वेन नवदेव प्रातस्थ स्तवनम्, दण्डदूतम् एकं दूतकाव्यमस्ति, प्रशस्तयः मुक्तककाव्यमस्ति। एते सर्वे प्रकाशिताः सन्ति। दण्डदूतं तु उत्तरप्रदेश संस्कृत संस्थान पक्षतः प्रकाशितः अस्ति। एतावती महान विभूतिः अस्माकं मध्ये विराजन्ते, एतत् अस्माकं सर्वेषां परं सौभाग्यमस्ति। पुनः अहं महाभागानां कृते वारं वारं धन्यवादान् व्याहरामि यत् भवन्तः अस्य सत्रस्य कृते स्वकीयं बहुमूल्यं समयं प्रदत्तवन्तः। कोटिशः धन्यवादाः महोदयेभ्यः। एतदेव उक्त्वा अहं मम वाणीं विरमयामि। पुनः पुनः धन्यवादाः। जयतु संस्कृतं, जयतु भारतम्। धन्यवादाः भगिनी। स्वागतं महोदयानाम्। अग्रे उत्तरप्रदेशसंस्कृतसंस्थानेन अनेकाः योजनाः प्रचलन्ति। तासु योजनासु ऑनलाइन सरलसंस्कृतसम्भाषणयोजनायां, गृहे गृहे संस्कृतम् इति योजनायाम्, अथ च योगपौरोहित्ययोजनायां प्रतिपदं मार्गदर्शनं करोति। तादृशं समन्वयन् विचक्षणं दिव्यरञ्जनमहोदयम् अत्र उपस्थितानां सर्वेषां वाचिक स्वागतं कर्तुं तथा च संस्थानस्य इतिवृत्तम् उदितुं सादरं विनिवेदयामि। दिव्यरञ्जन महोदय। वन्दे संस्कृतमातरं। संयोजिकायै धन्यवादाः। महोदयं हर्षस्य विषयः स्वतन्त्रतायाः अवसरे वयम् एतादृशम् एकं विशिष्टं विषयं स्वीकृत्य अत्र विशिष्टेभ्यः प्रेरकेभ्यः प्रेरणां प्राप्तुम् उपस्थिताः स्मः।
अस्माकं विषयः स्वतन्त्रता आन्दोलने संस्कृतस्य अथ च संस्कृतविदुषां च योगदानम् अस्मिन् विषये नूनमेव ते एव वक्तुं ज्ञापयितुं समर्थाः ये साक्षात् ज्वलन्त उदाहरणत्वेन अस्माकं समाजे विचरन्तः सन्ति। सर्वादौ अहम् अद्य अस्मिन् सत्रे उपस्थितानाम् अस्माकं सम्माननीयानां प्रेरकाणां डॉक्टर शालिग्राम शास्त्री वर्याणाम् उत्तर प्रदेश संस्कृत संस्थान पक्षतः हार्दं स्वागतं व्याहरामि। तत्र यथा विद्वांसः एव वदन्ति विदुषां तत्र सान्निध्यं विदुषां सान्निध्येन तावदेव पुण्यं प्राप्यते यावत् तीर्थदर्शनेन प्राप्यते। अद्य अत्र विदुषां सान्निध्यं वयं प्राप्नुमः अस्मत् सौभाग्यम्। अस्मिन्नेव क्रमे अस्माकं संस्थानस्य एव निदेशकवर्याणां येषां निर्देशने सर्वाः अपि योजनाः प्रचलन्तः सन्ति तेषाम् अथ च समेषामपि संस्थानस्य मान्यानाम् अधिकारिणां प्रशिक्षणप्रमुखानां प्रशिक्षणसमन्वयकानाम् अहर्निशं सेवमानानां अथ च यान् सत्रं न कदापि सम्भवेत् तादृशाणां समेषामपि सरस्वती साधन तत्पराणां प्रशिक्षुणामपि उत्तर प्रदेश संस्कृत संस्थान पक्षतः हार्दं स्वागतं व्याहरामि। यद्यपि अहं मन्ये भवन्तः समेपि संस्थानेन सह सुपरिचिताः, पुनरपि किञ्चित् अत्र संस्थानस्य वृत्तं कार्यं च सामान्येन प्रस्तौमि। यावदारभ्य संस्थानस्य स्थापना तावतारभ्य एकमेव लक्ष्यं संस्कृतभाषायाः प्रचारप्रसारः। तदर्थं सर्वाणि कार्याणि प्रचलन्ति, सर्वेपि कार्यक्रमाः भवन्ति, सर्वापि योजनाः प्रचलन्ति। तासु योजनासु काचित् विशिष्टा अन्यतमा इयं योजना ऑनलाइन माध्यमेन संस्कृतकक्षाः। अनया योजनया न केवलं भारतस्य अपितु बहूनां देशानां विद्यार्थिनः अपि लाभान्विताः भवन्ति। प्रतिमासं प्रायः 20 दिवसात्मकम् एकं सत्रं प्रचलति। तत्र स्तरद्वयं प्रथमस्तरम् उत्तीर्य पुनः द्वितीयस्तरं छात्राः पठन्ति। नूनमेव मन्ये समेऽपि छात्राः अस्माकं प्रशिक्षकाणां प्रयत्नेन संस्कृतभाषां वक्तुं समर्थाः भवन्ति। तथैव एका योजना गृहे गृहे संस्कृतमिति प्रदेशव्यापिनी योजना वर्तते। उत्तर प्रदेश संस्कृत संस्थानस्य प्रायः सर्वेष्वपि जनपदेषु एषा योजना ऑफलाइन माध्यमेन प्रचलति। पुनश्च अस्माकं संस्कृते निहितग्रन्थाः विद्याः सुरक्षिताः स्युः। तदर्थं योगकक्षाः, पौरोहित्यकक्षाः, ज्योतिष कर्मकाण्डादि कक्षाः अपि प्रचलन्ति। ये संस्कृतभाषां स्वीकृत्य यूपीएससी परीक्षां लिखितुम् इच्छन्ति तेषां कृते अपि अत्र अवसरः प्रदीयते। पुनश्च आवर्षं संस्कृतसम्मेलनानि, शोधसङ्गोष्ठयः, अस्माकं विदुषां गुरूणां च सम्माननकार्यक्रमः, छात्राणां कृते प्रतियोगिताः, एतादृशाः बहवः कार्यक्रमाः संस्थानमाध्यमेन आवर्षं प्रचलन्ति। तत्र अहं मन्ये भवन्तः समेऽपि सहायकाः एव। भवतां सहाय्येन संस्थानम् उत्तरोत्तरं स्वलक्ष्यपूर्तये अग्रे वर्धन् अस्ति।
अतः भवन्तः सदैव सहायकाः भवन्तु। यथा अत्र भवन्तः पठन्ति, इतः पठित्वा संस्कृतं ज्ञास्यन्ति, तत्र वक्तुं सक्षमाः भविष्यन्ति। परं प्रश्नः, केन सह वार्तां करिष्यन्ति, कैः सह वार्तां करिष्यन्ति, तदर्थम् आवश्यकं भवतः पारिवारिकाः, बान्धवाः, तत्र मित्राणि सर्वेपि संस्कृतभाषायां वक्तुं समर्थाः भवेयुः। तदर्थम् अन्यान् अपि प्रेरयन्तु। विधा का अस्ति इति भवन्तः सम्यक् जानन्ति। पञ्जीकरणं कारयन्तु, तान् प्रेरयन्तु। अत्र मुख्यं तु एतत्, किमपि तादृशं कष्टं नास्ति। यदा इच्छा, यस्मिन् समये, सम्पूर्णेऽपि दिवसे यस्मिन् समये समयः अस्ति, एका होरा वर्तते, तस्मिन् समये सः छात्रः, सः मनुष्यः पठितुं शक्नोति। पुनश्च वैशिष्ट्यमेतत्, सर्वापि कक्षाः, सर्वापि योजनाः निःशुल्कमेव प्रचलन्ति। अतः भवन्तः समेपि सहायकाः भवन्तु। अस्माकं भारतस्य देवभाषा या अस्ति संस्कृतभाषा, सा अस्माकं समेषामपि दैनन्दिनी व्यवहारिकी भाषा भवतु इति धिया वयं समेपि मिलित्वा कार्यं कुर्मः। चेत् नूनमेव समेषामपि व्यवहारिकी भाषा अस्माकं दैवीयगिरा भविष्यति। अतः पुनरेकवारं भवतां समेषामपि स्वागतं व्याहरन्, शुभकामनाः प्रयच्छन् स्वां गिरां विरमामि। धन्यवादः। धन्यवादः महोदयाय। पुनश्च भवतामपि हार्दिकं स्वागतं महोदय। अत्र अस्माकं केचन छात्राः काश्चन प्रस्तुतिं प्रस्तौतुम् इच्छन्ति। अतः आदौ संस्कृत एकलगीताय अहं निवेदयामि गीता भगिनी। गीता भगिनी अस्ति वा? आमस्ति। गीता गुणे इति वदतु, ततः सा आं महोदय, अहमस्मि। पश्यतु, इदानीं गीता गुणे इति श्रुत्वा आगच्छति। आम् आमां, क्षम्यतां भगिनी, गीता भगिनी। नमो नमः। गीतं गायनि वा? आमाम् आम्। अस्तु महोदय। कृपया वीडियो उद्घाटयतु। किं महोदय? वीडियो उद्घाटयतु। नमो नमः। ग्रामे नगरे समस्तराष्ट्रे रचयेम संस्कृतभवनं, रचयेम संस्कृतभवनं। ग्रामे नगरे समस्तराष्ट्रे रचयेम संस्कृतभवनम्। इष्टिकां विना मृत्तिकां विना केवलसम्भाषणविधया संस्कृतसम्भाषणकलया ग्रामे नगरे समस्तराष्ट्रे रचयेम संस्कृतभवनम्। शिशुबालानां स्मृतमुद्वचने, युवयुवतीनां मञ्जुभाषणे, वृद्धगुरूणां वत्सलहृदये रचयेम संस्कृतभवनम्, रचयेम संस्कृतभवनम्। अरुणोदयतः सुप्रभातं, शुभरात्रिमनिषि संवदेम, दिवानिशिं संस्कृतवचनेन रचयेम संस्कृतभवनम्, रचयेम संस्कृतभवनम्। सोदरसोदरी भावबन्धुरं, मातृप्रेमतो बहुजनरुचिरं, वचनललितं श्रवणमधुरम् संस्कृतभवनम्, रचयेम संस्कृतभवनम्।
मूलशिला सम्भाषणमस्य हिन्दुजनैक्यं शिखरमुन्नतं सोपानमश्रवणादिविधानं रचयेम संस्कृतभवनं ग्रामे नगरे समस्तराष्ट्रे रचयेम संस्कृतभवनं धन्यवादः धन्यवादः भगिनी। उत्तमं मधुरं गीतं भवती गीतवती, धन्यवादः। अग्रे अनुभवकथनाय अहं शशिबाला भगिनीं निवेदयामि। शशिबाला भगिनी। आं महोदय। सर्वेभ्यः नमो नमः। भवद्भ्यः सर्वेभ्यः स्वातन्त्र्यदिवसस्य हार्दिक शुभकामना। अहं शशिबाला देहल्यां च निवसामि। अहं सेवानिवृत्ता। चिरादपि वरं शिक्षा इति स्मृत्वा अहं संस्कृतं पठामि। संस्कृत भाषा मह्यम् अति रोचते। कक्षायाम् अस्माकम् अध्यापकाः महोदयाः अति कुशलेन पाठयन्ति। अस्माकं संशय निवारितुम् अध्यापकाः महोदयाः सदैव प्रयत्नं कुर्वन्ति। अहं प्रतिदिनम् अभ्यासं करोमि। वेदः, भगवद्गीता, रामायणं, महाभारतम् इत्यादि शास्त्राणि संस्कृत भाषायां विरचितानि। एतेषु शास्त्रेषु नीतियुक्ताः श्लोकाः सन्ति। किं करणीयं, किं न करणीयं, किम् आवश्यकं, किं न आवश्यकम्, एतत् ज्ञानम् अहं संस्कृत भाषायां प्राप्नोमि। अधुना अहं संस्कृत भाषायाः मूलं ज्ञानं प्राप्नोमि। अनुवादं न आवश्यकम्। अहम् अतीव भाग्यशालिनी अस्मि यत् अहं संस्कृतं पठितुम् अवसरं प्राप्तवती। अस्य कृते अहम् उत्तर प्रदेश संस्कृत संस्थानाय धन्यवादं करोमि। अहं मम गुरुवे अपि धन्यवादं व्याहरामि। एकेन श्लोकेन अहं स्ववाणीं विरमामि। येषां न विद्या न तपो न दानं ज्ञानं न शीलं न गुणो न धर्मः ते मेतु लोके भुवि भारभूताः मनुष्यरूपेण मृगाश्चरन्ति। जयतु संस्कृतं, जयतु भारतं। धन्यवादः। अग्रे धन्यवादाः भगिनी। अग्रे अस्माकम् एका छात्रा अस्ति, सा गोपीगीतं गातुमिच्छति। अतः गोपीगीतनिमित्तम् अहं हर्षदा भगिनीं निवेदयामि। हर्षदा बङ्गले भगिनी। बङ्गाळे। नमो नमः सर्वेभ्यो। हरि ओम्। अहं गोपीगीतं गायामि। जयति तेऽधिकं जन्मना व्रज श्रयत इन्दिरा शश्वदत्र हि दयितदृश्यतां दिक्षु तावकास्त्वयि धृतसवास्त्वां विचिन्वते शरदुदाशये साधु जातसत् सरसिजोदर श्री सुरतनाथ ते शुल्कदासिकादनिघ्नतो नेह किं वधः विषजलाप्ययात् व्यालराक्षसात् वर्षमारुतात् वैद्युतानलात् वृषमयात्मजात् विश्वतो भयात् वृषभते वयं रक्षितामुः न खलु गोपिका नन्दनो भवान् अखिलदेहिनाम् अन्तरात्मदृक् विखनसार्थितो विश्वगुप्तये सखौ देवां सत्त्वतां कुले विरचिता भयं वृष्णिधूर्यते चरणमीयुषां संसृतेर्भयात् करसरोरुहं कान्तकामदं
शिरसि धेहि न श्रीकरग्रहम् सुर करसरोरुहं कान्तकामदं शिरसि धेहि न श्रीकरग्रहम् व्रजजनार्तिहन् वीरयोषितां निजजनस्मयध्वंसि न स्मित भज सखे भवत् किङ्करीस्मनो जलरुहाननं चारुदर्शय प्रणतदेहिनां पापकर्शनं तृणचरानुगं श्रीनिकेतनं फणिफणार्पितं ते पदाम्बुजं कृषुकुचेषु न कृन्धि इच्छयाम् मधुरया गिरा वल्गुवाक्यया बुधमनोज्ञया पुष्करेक्षण विधिकरीरिमा वीरमुह्यति रसरसीधुनाप्ययस्वनः। नमो नमः। धन्यवादः। जयतु संस्कृतं जयतु भारतं वदतु संस्कृतम्। धन्यवादः भगिनी, बहु उत्तमं मधुरं गोपीगीतं भवती गीतवती। धन्यवादः भवत्यै। अग्रे संस्कृते सुभाषितानां शोभा अत्यन्त अस्ति एव, अतः सुभाषितकथनाय अहं ज्ञानदा भगिनी निवेदयामि। ज्ञानदा भगिनी। ज्ञानदा भगिनी। नमो नमः सर्वेभ्यः। मम नाम ज्ञानदा। अधुना अहम् एकं सुभाषितं गायामि। सत्यं ब्रूयात् प्रियं ब्रूयात् न ब्रूयात् सत्यमप्रियम् प्रियं च नानृतं ब्रूयात् एषः धर्मः सनातनः। भावार्थः, सत्य बोले और प्रिय बोले, पर अप्रिय सत्य न बोले और प्रिय असत्य न बोले। धन्यवादः। ऐसी सनातन रीति है। धन्यवादः। धन्यवादः ज्ञानदा भगिनी। धन्यवादः। अस्तु, अग्रे कालः समागताः। येषाम् उद्बोधनं श्रोतुम् अद्य वयम् अत्र उपस्थिताः सन्ति, अस्माकं ये प्रेरकाः सन्ति तेषाम् उद्बोधनस्य। अतः अहं निवेदयामि, सादरं विनिवेदयामि, अहम् अद्यतन अतिथिमहोदयं डॉक्टर शालिग्राम शास्त्री महोदयः कृपया अस्माकं मार्गदर्शनं कुर्वन्तु इति। महोदय भवन्तः म्यूट् सन्ति, माइक अनम्यूट कुर्वन्तु कृपया। महोदय म्यूट् मध्ये अस्ति महोदय। महोदय तत्र कैमरे के पास में एक माइक का ऑप्शन होगा, आप उस पर क्लिक करेंगे तो सम्यक भविष्यति। आम अधुना आयाति महोदय। इदानीं सम्यक् अस्ति। आं सर्वेभ्यः समुपस्थितेभ्यः प्रेष्ठेभ्यो भगिनीभ्यः एवं भ्रातृभ्यः नमो नमः। अद्य संस्कृतसंस्थानेन समायोजितायाम् अस्यां संगोष्ठ्यां स्वतन्त्रतान्दोलने संस्कृतस्य संस्कृतविषयांश कीदृशः सहयोगः आसीत् इत्यस्मिन् विषये अस्माभिः किञ्चित् वक्तव्यमस्ति। तस्मात् पूर्वम् अहं तावत् स्वीय नवदेव प्रातःस्थमतः भारतभ्रमणं कृतं
मङ्गलगानं प्रथमं श्राव्यते, तदनन्तरम् अहम् स्वीय विषये आगमिष्यामि। प्रातर्नमामि सुजलां सुफलां मनोज्ञां सस्यैर्भृतां सकललोकसुपुष्टिकर्त्रीम् अम्मामिमामृतश्रिमां करुणापराङ्गां गंगामिमामलकरीं सुषमा समेताम् शीर्षे विभाति हिमवान् मुकुटं यथैव सिन्धो सदैव चरणौ शुचितौ विधत्ते मंदाकिनी प्रभृतयां सरितस्वयस्यां सिंचन्ति शुभ्रहृदयं भुवमानतस्ताम् वन्दे हिरण्यनयनेन हृतां पुनीतां पृथ्वादिविर्नपृथिवीषु सदैव सेव्यां विन्ध्याद्रिमध्यरसनां हरिताम्बराभाम् हिन्दादिसागरवृतां बहुलप्रदेशाम् यत्रा भवन्नय विशिष्ट विनीत वीरा उपा सुदान निरता करुणाकराश्च सावित्री जानकी मदालसिकादयश्च सीमन्तनीषु सततं तिलकायमानाम् देवासु जन्म ग्रहणाय च कामयन्ते वेदास्तथा हि विलसन्ति यदीय भूमौ नारापुराण निगमागम शास्त्र जातान्नध्वान मत्र जगताम् उपदेशयन्ते इति भारतभूमं प्रणम्य साम्प्रतम् अस्माभिः ये वैः अस्यां सभायां समुपस्थिताः देशां राज्ञाः संस्कृतां राज्ञाः समुपस्थिताः सन्ति तेभ्यः आशीर्वादान् संयोज्य यतोहि अस्मदीयाः सर्वे पौत्रतुल्याः पुत्रीतुल्याः सन्ति। यस्मात् कारणात् सर्वेभ्यः सादरं सस्नेहम् आशीर्वादान् संयोज्य पुनः तावत् अस्मिन् विषये अहं तावत् वक्तुं समर्थोऽस्मि। विषया विद्यते अथ तावत् विद्यमाना या संसारिका विद्यते वैष्णवी इत्याख्या तथा च यया स्तुत्या अहं नियोजितोऽस्मि अस्मिन् कार्ये तर्हि तां स्तुतिं कृत्वा पुनश्च सर्वेभ्यः समायोजकेभ्यः एवं अत्र समुपस्थितेभ्यः सर्वेभ्यः नमो नमः इति कुर्वन्नहं तावद्व्याहरामि। यत् विषया विद्यते स्वतन्त्रान्दोलने संस्कृतस्य एवं संस्कृत विदुषां योगदानं संस्कृत विदुषां योगदानं। तैः प्रथमं तु तावत् अस्माभिः एतद् विचारणीयमस्ति यत् स्वतन्त्रान्दोलनं स्वातन्त्र्यं का वै स्वतन्त्रता केन अहं प्रतिबद्धः केषाम् अहं तावत् पठन्तः आस्म एतद् विचारणीयं किं स्वातन्त्र्यं ते पराधीनत्वं पारतन्त्र्यं स्वाधीनत्वं स्वातन्त्र्यं स्वतन्त्रता स्वाधीनता विद्यते। स्वाधीनतायां सुखं यतोहि सुख दुःख्यो
परिभाषां कुर्वन् केनचित् विद्वांसः कथितमस्ति यत् सर्वं पारतन्त्र्यं परतन्त्रतायां सर्वं दुःखं स्वतन्त्रतायां सर्वं सुखम्। अस्मात् कारणात् स्वातन्त्र्यं यतोहि सर्वे स्वातन्त्र्यं वाञ्छन्ति। स्वर्णपिञ्जरेऽपि निबद्धः सुखः, स्वर्णपिञ्जरेऽपि निबद्धः सुखः न सुखं शेते न सुखम् अनुभवति। हिंदी भाषायां भी उक्तमस्ति वेणी तो कारा का द्योतक, वेणी तो कारा का द्योतक चाहे मणि कुंदन की हो। वेणी चेत बाधा विद्यते तर्हि सा वेणी है ना, वेणी दुःखस्य कारणं भवति, स्वतन्त्रतायां सुखं भवति। कश्चिदपि तावत् परतन्त्रतायां निवासं कर्तुं न इच्छति, सर्वे स्वतन्त्रताम् इच्छन्ति। स्वातन्त्र्यम् उक्तमस्ति तावत् डॉक्टर श्रीधर भास्करेण स्वीय रचना मंदोर्मिमालायां नहीं खलु दुःखं है ना, नहीं खलु दुःखं पारतन्त्रेण तुल्यं दुःखं नास्ति। स्वातन्त्र्यमेव सुखं पारतन्त्र्ये एव दुःखं। कवयित्री क्षमाराव पंडिता स्वीय सत्याग्रह गीतायाम् उक्तवती स्वातन्त्र्यादपि भूतानां प्रेमन्न विद्यते। स्वतन्त्रताया अन्यत् किमपि न विद्यते। अस्माकं भारतवर्षे कियन्ति कष्टानि अस्माभिः सर्वैः भुक्तानि एतत् भवन्तः विजानन्त्येव। भवन्तः न जानन्तु नाम यतोहि भवतां जन्म स्वातन्त्रदेशे अभवत्। स्वतन्त्रता समये भवतीनां सर्वेषां सर्वासां च जन्म स्वतंत्रता काले अभवत्। अहं तु परतंत्रता काले जनि लब्धवान्, यतोहि अस्माकं जन्म 1940 ईस्वी वर्षे समभवत्। तदानीन्तने काले भारतवर्षः परतन्त्र आसीत्। अस्मात् कारणात् अहं तावत् तदानीन्तने काले का स्थितिः आसीत्, कीदृशं जीवनम् आसीत् सर्वेषां जनानाम्, एतत् अहं सम्यक्तया जानामि। अस्मात् कारणात् एतत् अहम् अनुभवामि यत् वस्तुतः परतन्त्रतायां कियत् दुःखं भवति, कीदृशं च भवति, एतत् सर्वम् अहं सम्यक्तया जानामि। स्वतन्त्रता आन्दोलनस्य आवश्यकता कस्मात् कारणात् पतिता? अस्मात् कारणात्। यतोहि सर्वे परतन्त्रता न किमपि स्वतन्त्रतया किमपि कर्तुं शक्नुवन्ति स्म। अस्मात् कारणात् परतन्त्रतायां दुःखमेव भवति। अस्मात् कारणात् यदा अस्माभिः सर्वैः पारतन्त्र्यं दुःखं भुक्तं तर्हि सर्वे विचारितं कथं स्वतन्त्रता स्याम्। अस्मात् कारणात् एव सर्वे भारतवासिनः ये वै राष्ट्रभक्ताः आसन् ते स्वतन्त्रान्दोलने संसक्ता अभूवन्। तेषां प्रयासेन तेषां बलिदानेन अस्माभिः तावत् स्वातन्त्र्यं समुपलब्धम्। तस्मिन् स्वतन्त्रान्दोलने संस्कृत विदुषांच कः सहयोगा एतत् ज्ञानाय अस्माभिः यदा संस्कृत साहित्यं
संस्कृतस्य ये वै ग्रन्थाः सन्ति सर्वप्रथमम् आदिग्रन्थाः है ना वेदाः सन्ति। वेदेषु अपि अस्माभिः राष्ट्रस्य कृते न जाने कियन्ताः है ना कियन्ति उदाहरणानि अस्माभिः तावत् दृश्यन्ते। यथा कथ्यते यत् मातृदेवो भव पितृदेवो भव आचार्य देवो भव तथैव राष्ट्रदेवो भव एतद् वैदिक वाक्यं विद्यते। तर्हि राष्ट्रदेवो भव तर्हि राष्ट्रदेवः चेत् राष्ट्रदेवा विद्यते राष्ट्रम् अस्माकं देवतुल्यं विद्यते। तर्हि अस्माभिः देवतुल्येनैव तस्य सेवा करणीया देवतुल्येनैव तस्य सेवा करणीया। वेदेषु एतद् उपलभ्यते राष्ट्रे वयं जाग्र्यां पुरोधाः वयं पुरोधाः राष्ट्रे सदा जाग्र्यां राष्ट्ररक्षायै सदा सन्नद्धाः स्याम वयम् एतत् तावतो वेदः कथ्यते। यतोहि माता भूमि पुत्रोऽहं पृथिव्या चेत् अस्माकं माता भारत माता अस्माकं माता मातृतुल्या विद्यते तस्याहं पुत्रः अस्मि। तर्हि पुत्रत्वेन अस्माकं कर्तव्यं विद्यते अस्माभिः सर्वैः मिलित्वा एतद् देशस्य राष्ट्ररक्षा करणीया। क्योंकि ये मातृतुल्यायाः अस्याः भारतभुवः सम्यक्तया प्राणपणेन बलिदानेन तावत् अस्माभिः सेवा करणीया। यतोहि वेदेषु एवं च सर्वत्र पुराणेषु आधुनिक साहित्ये अर्वाचीन प्राचीन साहित्ये सर्वत्र तावत् स्वीय देशस्य गौरवं स्वीय देशस्य प्रशंसा सर्वत्र तावत् समुपलभ्यते। श्रीमद्भागवत महापुराणेपि कथितं गायन्ति देवा किल गीतकानि धन्यासु ते भागे स्वर्गापि वर्गास्पदे हेतुभूते भवन्ति भूया पुरुषा सुरत्वात्। वैष्णवी भवती शृणोति तावत् तर्हि भारत एतत् तावत् यत् अस्माकं भारतवर्षा स्वर्गतुल्या विद्यते। यदा यदा तावत् अत्र आर्याणां साम्राज्यमासीत् केवलम् आर्याणामेव अत्र तावत् साम्राज्यमासीत् तदानीन्तने काले यम् अस्माकं धरा स्वर्गतुल्या आसीत् धन धान्य समन्विता आसीत् ज्ञान विज्ञान संयुता आसीत् ज्ञान विज्ञान समन्विता आसीत् एतादृशी अस्माकं धरा यदा तावत् यवनैः एवं च आङ्ग्लज्ञैः अधिकृता तदानीन्तने काले एतस्या धरायाः एतस्या भारतभुवः सम्पूर्णं वैभवं तैः कुलङ्गारैः तावत् नष्टम् एवं च वयं पराधीनतायां स्थापिता है ना। तदानीन्तने काले कीदृशी आसीत् अस्माकं इयं धरा एतदपि अस्माभिः लिखितं यत् स्वर्णचट्का आसीत् यं भारतभूः तदानीन्तने काले स्वर्णचट्का इव आसीत्। किन्तु आक्रामिता बहुविधैः यवनाङ्गलज्ञैः नष्टीकृता मम सुसंस्कृति राष्ट्रसेव्या देवालयस्य लुठिता तु सुवर्णचट्का भूयोपि जीवति धरा मम भारतीया। यं स्वर्णचट्कतुल्या यम् अस्माकं भारतभूः यवनाङ्गलज्ञैः है ना यवनैः आङ्ग्लज्ञैः गोरण्यैः यं तावत् धरा है ना धर्षिता अस्मात् कारणात् या अस्माकं संस्कृति यद् अस्माकं संस्कृतस्य गौरवं सर्वेषु देशेषु सर्वस्मिन् विश्वस्मिन्
अव्यक्तमासीतो तत् सर्वं तावत् विनष्टम्। उक्तमस्ति एतत् यत् एतद्देश प्रसूतस्य सकाशात् दग्धजन्मना त्वं स्वं चरित्रं शिक्षेण पृथिव्यां सर्वमानवाः। अयम् अस्माकं देशः एतादृशः आसीतो यस् अस्मात् देशात् अस्मिन् देशे समुद्भूता ये वै विद्वांसाः आसन् तेषां छत्रछायायां विश्वस्य सर्वे जना आगच्छन्ति स्म। एवं तो संस्कृतेः सभ्यतायाः शिक्षां गृहीतवन्तः आसन्, किन्तु तेषां यवनानाम् आङ्ग्लज्ञानाम् आक्रमणेन यम् आक्रामिता एवं च एतस्य वैभवं तैः गृहीतं तैः हृतम् अस्मात् कारणात् अस्माकं न एतादृशी सञ्जाता। किन्तु संस्कृतस्य योगदानं तु एतादृशं विद्यते सर्वत्र तावत् न जाने कियन्ता ग्रन्था एतादृशा विद्यन्ते यत्र सर्वत्र तत्र तावत् भारतवर्षस्य गौरवम् एवं च भारतवर्षस्य रक्षार्थं प्राणपणैः अस्माभिः त्यागः करणीयः। एतत् तावत् शिक्षितमस्ति, एतत् शिक्षितमस्ति। अस्मात् कारणात् संस्कृते गीतायामपि भगवान् श्रीकृष्णः व्याहरति अर्जुनं प्रति यत् देशरक्षार्थं धर्मरक्षार्थं युद्धाय कृतनिश्चयं कृत्वा भवति तावत् उत्थातव्यं जागृतव्यम्। एवं तावत् दुष्टं विनाशं विधाय अस्माभिः तावत् तस्य रक्षार्थं प्रयासनीयम्। तस्मात् कारणात् अस्माभिः सर्वैः देशस्य रक्षार्थं प्रयासः कृता। एवं तस्मिन् से महत् योगदानम् अधुनापि ये वै मदन मोहन मालवीय सदृशाः ये संस्कृतज्ञाः विद्वांसाः आसन् तैः तावत् प्रयासः कृतः एतस्य देशस्य वैभवं प्राप्ताः। संस्कृतस्य विद्वांसाः गोलवलकर महोदयाः ये वै राष्ट्रीय सेवक संघ सरसंघ चालकाः आसन् तैः महाभागैः तेभिः तावत् संस्कृतज्ञाः तैः महाभागैः कीदृशः प्रयासः कृतः यान् प्रयासः एतस्य देशस्य संरक्षणाय यत् योगदानं दत्तं तावत् तैः महाभागैः गच्छन्तु नाम इमे तु तावत् विद्वान् अस्माकं जनपदे अस्माकं तिस्रा चतुस्रा त्रयः चत्वारः पञ्चवा संस्कृतस्य विद्वांसाः अभवन् यैव भारतराष्ट्रस्य कृते बलिदानं प्रदत्तं। तेषु महाभागेषु आचार्य विश्वनाथ व्यास महाभागाः, पंडित बालमुकुंद शास्त्री महाभागाः तथा च पंडित शंकरदयाल शास्त्री महाभागाः इमे स्वतंत्रता संग्राम सेनानिनः आसन्। यही महाभागैः कतिधा कारागारे गमनं कृतम् एवं च देशरक्षायै स्वकीयान् प्राणान् प्रदत्तवन्तः। इमे कारागारं सेवितवन्तः। इमे अस्मात् कारणात् संस्कृते यतोहि प्रथमं तु तावत् संस्कृतस्य स्तुति प्रथमं तावत् संस्कृतस्य एव वैभवम् आसीत्। संस्कृतज्ञाः एव आसन् ये वै देशरक्षार्थम् एवं स्वीय संस्कृत संरक्षणार्थं संरक्षणार्थं कार्यं कृतवन्तः। अस्मात् कारणात् संस्कृत इमे सर्वे न जानन्ति यत् तावत् संस्कृतानुरागिणां कियत् योगदानं विद्यते न जानन्तु नाम, किन्तु वयं तु जानीमः यत् संस्कृतज्ञाः यादृशा देशभक्ता भवितुम् अर्हन्ति तादृशं
तादृशः कश्चिदपि देशभक्ता भक्तुं न शक्नोति। यतोहि देशभक्ति तु अस्मान् पाठ्यते एव, अस्मभ्यः देशभक्ति तु पाठ्यते एव। सर्वत्र तावत् देशभक्तियुक्तं है न संघस्य गीतं विद्यते, संघस्य गीतं विद्यते। क्या है यम मातृभूमि नमस्ते सदा वत्सले मातृभूमि, नमस्ते सदा वत्सले मातृभूमे तुदीयाय कार्याय बद्ध कटीयम। एतत्तु संघस्य गीतं विद्यते, संस्कृते गीतं विद्यते, एवं च संस्कृतज्ञैः एव लिखितमस्ति। संस्कृतज्ञैः एतादृशा भाषा कृता अस्ति, तस्मात् कारणात् अहं तावत् कथितुं शक्नोमि यत् संस्कृतज्ञानाम् एवं च संस्कृतभाषायाः स्वतन्त्रान्दोलने योगदानं सञ्जातं, तादृशं योगदानं कैश्चिदपि न दत्तं, है न। अतः वयं गौरववन्तः, सुखियं गरिमावन्तम् अनुभवामि आत्मानं। यतोहि अस्माकं पूर्वजैः, अस्माकं संस्कृतज्ञैः देशस्य कृते महत् बलिदानं कृतम् इति कथयित्वा सर्वेभ्यो साधुवादान् प्रदाय अहं तावत् सुखियं सम्भाषणं विरजामि, नमस्करोमि एवं च सर्वान् साधुवादान् व्याहरामि। वयं स्तुतिम् अतिशयेन तावत्, यतोहि तया अहं तावत् संयोजितोऽस्मि अस्मिन् कार्ये। अतः ते अति आशीर्वादं प्रदाय इयं तावत् सुधा, है न, सुधा दृष्टमानते तै सुधायै भवत्यै सर्वाभ्यः अपि तावत् साधुवादान् प्रदाय अहं तावत् सुखियां वाणीं विरजामि। नमोऽस्तु। नमो नमः। नमो नमः। कोटिशः धन्यवादाः महोदयाय। स्वतन्त्रता आन्दोलने संस्कृतस्य संस्कृतविदुषां च योगदानम् अस्मिन् विषये भवन्तः बहु सारल्येन वात्सल्येन च अस्मान् बोधितवन्तः। एतदर्थं भवद्भ्यः हार्दिकं स्वागतम्। अग्रे काचन प्रस्तुतयः इतोपि अवशिष्टाः सन्ति, तासु एका एव अवशिष्टा एव। गीता श्लोक गायनाय अहम् अस्माकं छात्रा पुष्पा दाहर